ఓం ధ్యానం శ్రీవేంకటాచలాధీశం శ్రియాధ్యాసితవక్షసం శ్రితచేదనమందారం శ్రీనివాసమహం భజే. మునయ ఊచుః సూత సర్వార్థతత్త్వజ్ఞ సర్వవేదాంతపారగ येन चाराधितः सत्यः श्रीमद्वेङ्कटनायकः. भवद्यभीष्टसर्वार्थ प्रतस्तद्ब्रूहि नो मुने इति पृष्टस्तथा सूतो ध्यात्वा सात्मनि तत्क्षणात् उवाच मुनिशार्दूलान् श्रूयतामिति वै मुनिः. श्रीसूत उवाच अस्ति किञ्चिन्महद्गोप्यं भगवत्प्रीतिकारकम् पुराशेषेण कथितं कपिलाय महात्मने. नाम्नामष्टशतं पुण्यं पवित्रं पापनाशनम् आदाय हेम पद्मानि स्वर्णधीः सम्भवानि च. ब्रह्मा तु पूर्वमभ्यर्च्य श्रीमद्वेङ्कटनायकम् अष्टोत्तरशतैर्दिव्यैर्नामभिर्मुनिपूजितैः स्वाभीष्टं लब्धवान् ब्रह्मा सर्वलोकपितामहः. भवद्भिरपि पद्मैश्च समर्च्यैस्तैश्च नामभिः तेषां शेषनगाधीश मानसोल्लासकारिणां नाम्नामष्टशतं वक्ष्ये वेङ्कटाद्रिनिवासिनः. आयुरारोग्यतं पुंसां धनधान्यसुखप्रदं ज्ञानप्रदं विशेषेण महदैश्वर्यकारकम्. अर्चयेन्नामभिर्दिव्यैः वेङ्कटेशपदाङ्गितैः नाम्नामष्टशतस्यास्य ऋषिर्ब्रह्मा प्रकीर्तितः. छन्दोऽनुष्टुप् तथा देवो वेङ्कटेश उदाहृतः. नीलकोक्षीरसम्भूतो बीजमित्युच्यते बुधैः. श्रीनिवासस्तथा शक्तिर्हृदयं वेङ्कटाधिपः. विनियोगस्तथा भीष्ट सिद्ध्यर्थे च निगद्यते. ॐ नमो वेङ्कटेशाय शेषाद्रिनिलयाय च वृषदृग्गोचरायाथ विष्णवे सततं नमः. सतञ्जनगिरीशाय वृषाद्रिपतये नमः. मेरुपुत्रगिरीशाय सरस्वामितटीजुषु कुमाराकल्पसेव्याय वज्रिधृग्विषयाय च सुवर्चलासुधन्यस्त सैनापद्यपराय च रमाया पद्मनाभाय सदा वायुस्तुताय च त्यक्तवैकुण्ठलोकाय गिरिकुञ्जविहारिणे हरिचन्दनगोत्रेन्द्र स्वामिने सततं नमः. शङ्कराजन्यनेत्राब्ज विषयाय नमो नमः. वसुपरिचरद्रात्रे कृष्णाय सततं नमः. अब्धिकन्यापरिष्वक्त वक्षसे वेङ्कटाय च सनकादिमहायोगी पूजिताय नमो नमः. देवजिप्त्रमुखानन्द दैत्यसङ्घप्रणाशिने इति शेषेण कथितं कपिलाय महात्मने. कपिलाख्यमहायोगी सकाशात्तु मया श्रुतं ततुक्तं भवतामद्य सत्यः प्रीतिकरं हरेः.